सर्वेभ्यो नमो नमः। भारतस्य संविधानम् उद्देशिका। वयं भारतस्य जनाः। भारतं सम्पूर्णं प्रभुत्वसम्पन्नं समाजवादिनं सम्प्रदायपेक्षं लोकतन्त्रात्मकं गणराज्यं दातुं तस्य समस्तं नागरिकांश सामाजिकम् आर्थिकं राजनीतिकं च न्यायं विचारस्य अभिव्यक्ते आस्थाय धर्मस्य उपासनायाश्च स्वतन्त्रतां प्रतिष्ठाय अवसरस्य च समतां प्रापयतु। तेषु सर्वेषु च व्यक्तिगौरवस्य राष्ट्रस्य एकताया अखण्डतायाश्च सुनिश्चयतां बन्धुतां वर्धयतु। दृढसङ्कल्पा अस्याम् अस्मदीयायां संविधानसभायाम् अद्य क्रिस्तीय नवचत्वारिंशदधिकं नवदशकं तमे वर्षे नवम्बर् मासस्य षड्विंशतितमे दिनाङ्के षडधिकं द्विसहस्रतमे विक्रम संवत्सरे मार्गशीर्षे शुक्लपक्षे सप्तम्यां एते विधं संविधानं अङ्गीकृतं।